गङ्गातरङ्गरमणीयजटाकलापौ गौरी निरन्तरविभूषितवामाभागम् नारायणप्रियमनङ्गमदापहारौ वाराणसीपुरपतिं भज विश्वनाथम्। वाचामगोचरमनेकगुणस्वरूपौ वागीश विष्णुसुरसेवितपादपीठम् वामेन विग्रहवरेण्यकळत्रवन्तौ वाराणसीपुरपतिं भज विश्वनाथम्। भूतादिपं भुजगभूषणभूषिताङ्गम् व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसीपुरपतिं भज विश्वनाथम्। सीतांशुशोभितकिरीटविराजमानौ पालेक्षणानलविशोषितपञ्चबाणम् नागादिपारचितबासुरकर्णपूरौ वाराणसीपुरपतिं भज विश्वनाथम्। पञ्चाननं दुरितमत्तमतङ्गजानाम् नागान्तकं धनुजपुङ्गपन्नघानाम् दावानलं मरणशोकजराटवीनाम् वाराणसीपुरपतिं भज विश्वनाथम्। तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपि राजितमप्रमेयम् नागात्मकं सकलनिष्कळमात्मरूपौ वाराणसीपुरपतिं भज विश्वनाथम्। आशां विहाय परिहृत्य परस्य निन्दाम् पापेरतिं च सुनिवार्य मनः समाधौ आधाय हृत्कमलमध्यगतं प्रदेशौ वाराणसीपुरपतिं भज विश्वनाथम्। रागादिदोषरहितसृजनानुरागौ वैराग्यं शान्तिनिलयं गिरिजासहायं माधुर्यधैर्यशुभगं गरळाभिरामौ वाराणसीपुरपतिं भज विश्वनाथम्। वाराणसीपुरपते स्तवनं शिवस्य व्यासोक्तमस्तकमिदं पठित मनुष्यः विद्यां श्रियौ विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। विश्वनाथाष्टकमिदं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते इति व्यासप्रणीतम् श्रीविश्वनाथाष्टकम् सम्पूर्णम्।